नमस्कारः। श्रीलङ्कादेशे संस्कृतभाषायां वातावरणं कीदृशः इति किञ्चित् वक्तुं प्रयत्नं करोमि। संस्कृतभाषायां सम्भाषणविषये च अहम् अल्पज्ञः अस्मि। अतः संस्कृतभाषासम्बन्धे भाषादोषाः वा विषयदोषाः सन्ति चेत् क्षम्यताम्। ते दोषाः तत्रैव त्यज्या इति एतावदेव मम प्रथमनिवेदनम्। जनानां संस्कृतभाषाविषये धारणा सन्ति। संस्कृतभाषा क्लिष्टं कठिनं वर्गविशेषाणां ब्राह्मणानां पुरोहितानां भाषा। सामान्यः वयं संस्कृतेन सम्भाषणं कर्तुं न शक्नुमः इति। तत् योग्यं नास्ति। संस्कृतभाषा वयं सर्वे सम्भाषणं कर्तुं शक्नुमः। श्रीलङ्कादेशे प्राथमिकविद्यालये वा मध्यमहाविद्यालये वा महाविद्यालये वा संस्कृतभाषा पठन पाठन कार्यं शिक्षणं न कुर्वन्ति। केवलं पारिवारिक आयतनेषु संस्कृतशिक्षणं कुर्वन्ति। अपि च कतिपयविश्वविद्यालयेषु संस्कृतशिक्षणं प्रचलति। यक्कल आयुर्वेदविद्यालये संस्कृतवर्गः अस्ति इति अहं जानामि। तत्तु उत्तमम्। अन्य कुत्रापि संस्कृतभाषाशिक्षणं श्रीलङ्कादेशे न कुर्वन्ति। संस्कृतं नाम दैवी वाग् इति व्याख्याता महर्षिभिः। तत् वैशिष्ट्यम् आवहन्ति। इयं संस्कृतभाषा मृतभाषा इति केचित् वदन्ति। तत् कथनम् अयोग्यम् इति मत्वा भारतदेशीयाः अपि इदानीन्तने अवसरे तत् कथनं दूरीकरणाय अपहरणाय महत् प्रयत्नं कुर्वन्ति। सम्भाषणशिबिरः चालयन्ति, सम्भाषणकक्षा प्रचलन्ति कुर्वन्ति इत्यादि इत्यादि विविधकार्यक्रमं ते चालयन्ति संस्कृतभाषा प्रचाराय, संस्कृतभाषा प्रवर्धनाय। अस्मिन् देशे संस्कृत आचार्याः सन्ति, अध्यापकाः, महाचार्याः सन्ति, प्राज्ञाः सन्ति। ते अपि मिलित्वा तद्विषये किञ्चित् कर्तुं चिन्तनीया योग्यम् इति अहं वदामि। भाषणं करोति इति भाषा। एतत् रीत्या वयं सर्वेपि संस्कृतभाषया सम्भाषणं कर्तुं प्रयत्नं कुर्मः चेत् तत् उत्तमं भवेत्। सम्भाषणे असमर्था या कापि भाषा विश्वे नास्ति इति अहं चिन्तयामि। दैनन्दिन जीवने वयं संस्कृतभाषा
सम्भाषणं कुर्मः चेत् संस्कृतभाषा जीवभाषा भवेत्। संस्कृतभाषा अपि सम्भाषणे समर्था। केचित् वदति संस्कृतभाषा मृतभाषा, केवलं पठनं, केवलं पाठनं, केवलं लेखनं, सम्भाषणे असमर्था इति। सम्भाषणे असमर्था भाषा अस्ति चेत् तत् पठनेन किं प्रयोजनम् इति चिन्तनीयम्। परन्तु संस्कृतभाषा सम्भाषणे समर्था। अभ्यासः नास्ति इति कारणेन संस्कृतभाषा संस्कृतेन सम्भाषणं कर्तुं न शक्नुवन्ति इति कथनम् अपि अयोग्यम्। अभ्यासः कुर्वन्ति चेत् सम्भाषणे समर्थाः भवन्ति। चिन्तयतु, आङ्ग्लभाषा पठति, पाठयति, अभ्यासः अपि कुर्वन्ति। कथने सम्भाषणे योग्यः भवति। संस्कृतं पठति, व्याकरणं जानाति, अन्यत् सर्वे जानन्ति, परन्तु सम्भाषणे असमर्थः। किमर्थम्? अभ्यासः नास्ति इति कारणेन संस्कृतभाषा सम्भाषणे असमर्थः। अतः वयं वदामि, अहं संस्कृतभाषा सम्भाषणे अभ्यासं कुर्वन्तु। अभ्यासं कुर्वन्ति चेत् सम्भाषणे समर्थः भवेयुः। अथ वयं प्रयत्नं कुर्मः चेत् सम्भाषणे समर्थाः। तद्विषये भारतदेशीयः अपि तद्दोषः अपहरणाय, दूरीकरणाय महत् प्रयत्नं कुर्वन्ति इति अहं जानामि। अतः अहं वदामि, अस्मिन् देशे अपि आचार्य, अध्यापक, अध्यक्षक, नियोज्याध्यक्षक, संस्कृतविषयसम्बन्धे सर्वे मिलित्वा संस्कृतभाषा प्रवर्धनाय किञ्चित् करणं योग्यम्। अतः आगामि काले संस्कृतभाषा शिक्षणे समस्या आगच्छति। वयं सर्वे जानीमः, नूतने अपि शिष्याः ह्रियमाणा भवन्ति। संस्कृत अध्ययनशिक्षा छात्राः ह्रियमाणा भवन्ति। संस्कृत शिष्यसङ्ख्या वर्धनीया चेत् संस्कृतभाषाविषये किञ्चित् कर्तुं योग्यम्। यदा वयं संस्कृतभाषया सम्भाषणं कुर्मः चेत् संस्कृतभाषा अग्रे गच्छति। चिन्तयतु, वयं संस्कृतभाषया सम्भाषणं कुर्मः, तत् श्रुत्वा, तत् व्यवह्रियमाणं संस्कृतं दृष्ट्वा श्रुत्वा केवलं न सामनेरः, केवलं न भिक्षवः, अन्ये बालकाः, बालिकाः, युवकाः अपि संस्कृतभाषा पठन्ति। प्रथमं संस्कृतभाषा सम्यक् पाठनं करोतु।
रुचिकराः रुचिकरस्वरूपेण पाठयति तदा शिष्यः अपि रुचिकरस्वरूपेण संस्कृतभाषा पठति। तत् संस्कृतभाषा आगामिकाले शिष्यसङ्ख्यावर्धनाय भविष्यति एव। 10 वर्षपर्यन्तम् इदानीं तावत् 10 वर्षपर्यन्तं संस्कृतं पठित्वा संस्कृतशिक्षणं कृत्वा स्वस्य परिचयं कर्तुं न शक्नुवन्ति स्थितिः अस्ति चेत् भाषाप्रयोगः कर्तुं न शक्नुवन्ति चेत् भाषापठनेन किं प्रयोजनम्? अतः सम्भाषणमेव मुख्यः कारणः भवति। भाषायाः प्रथमं व्याकरणं न आगच्छति, प्रथमं सम्भाषणम् एव, पश्चात् व्याकरणम् आगच्छति। परन्तु अस्मिन् देशे समस्या का इति विचारणीया। सर्वे व्याकरणं पाठयन्ति, व्याकरणं पठन्ति। संस्कृतभाषायापि स्थितिः एतावत् एव, मागधीभाषायाः स्थितिः अपि एतावत् एव। अतः सम्भाषणे असमर्थः। प्रथमं सम्भाषणं करोतु, सम्भाषणं पाठयतु, पश्चात् तत् रीतिः व्याकरणं पाठयतु। अतः भाषा जीवभाषा भवेत्। नास्ति चेत् केवलं व्याकरणपठनेन भाषा अग्रे न गच्छति। अतः वयं सर्वे मिलित्वा आचार्यः, प्राचार्यः, अध्यापकाः, सर्वे अध्यक्षकाः, संस्कृतनियोज्य अध्यक्षकाः, पारिवेणिक विषये बहु सन्ति। ते सर्वे मिलित्वा चर्चा कर्तुं योग्यम् अस्ति संस्कृतभाषा विषये किं करणीयम् इति। संस्कृतभाषा प्रवर्धनाय सर्वे मिलितुं योग्यम् इति चर्चां कृत्वा, चायपानं कृत्वा, किञ्चित् खादित्वा पुनरागच्छन्ति चेत् संस्कृतभाषा प्रवर्धनाय किञ्चित् न भवति। तेन संस्कृतभाषा अग्रे न गच्छति। परन्तु वयं सर्वे मिलित्वा चर्चा कुर्मः। संस्कृतभाषा अग्रे गन्तुं किं कुर्मः? वयं सर्वे किं कार्यक्रमं कर्तुं योग्यम् इति चर्चा करणीया। अतः उत्तमं भवेत् संस्कृतभाषा अग्रे गन्तुम्। अहं प्रथमम् अपि उक्तवान्, शिष्यसङ्ख्या अपि ह्रियमाणा भवन्ति। शिष्यसङ्ख्या वर्धनाय किञ्चित् कर्तव्यम् एव। तद्विषये चर्चा करणीया, चिन्तनीया। वयं सर्वे मिलित्वा किं करणीया इति शिष्यसङ्ख्या वर्धनाय। अहं भावयामि तद्विषये मुख्यः कारणं सम्भाषणम्। संस्कृतेन सम्भाषणं कर्तुम् अभ्यासः नास्ति इति कारणेन संस्कृतभाषा मृतभाषा, रुचिकरा न भवन्ति। संस्कृतभाषा आकर्षकरूपेण संस्कृतभाषा पाठनं कुर्वन्ति चेत् शिष्यसङ्ख्या अपि वर्धयन्ति। अतः श्रीलङ्कादेशे पारिवेणिक प्रथम कक्षा स्तरतः विश्वविद्यालय स्तरपर्यन्तं संस्कृत पठन पाठन विधि परिवर्तनं भवेत्।
संस्कृतभाषा जीवभाषा भवेत्। अथ अहं निवेदयामि तत् विधिपरिवर्तनं करणीयं, तत् उत्तमं भवेत् संस्कृतभाषा प्रवर्धनाय।